चतुष्षष्ट्या तन्त्रैः सकलमतिसन्धाय भुवनं स्थितस्तसिद्धि प्रसवपरतन्त्रै पशुपतिः पुनस्त्वन्निर्बन्धा अखिलपुरुषार्धैकघटना स्वतन्त्रं ते तन्त्रं क्षितितलमवातीतरदिधम् शिवशक्तिः कामः क्षितिरथरविशीतकिरणः स्मरो हंस शेक्रस्तधनु च परामार हरयः अमिहृल्लेखाभिस्तिसृभिरवसानेषु घटिताः भजन्ते वर्णस्ते तव जननि नामावयवतां स्मरं योनिं लक्ष्मीं त्रितयमिदमाधौ तव मनोर् निधायैके नित्ये निरवधिमहाभोगरसिकाः भजन्ति त्वां चिन्तामणि गुणनिबद्धाक्षवलयाः शिवग्नौ जुह्वन्तः सुरभिकृतधाराहुतिशक्तैः शरीरं त्वं शम्भोः शशिमिहरवक्षोरुहयुगम् तवात्मानं मन्ये भगवति नवात्मानमनघम् अतस्तेषः शेषि त्वयि अभयसाधारणतया स्थितः सम्बन्धो वा समरसपरानन्दपरयोः मनस्त्वं व्योम मरुदसि मरुत्सारधिरसि त्वमापस्त्वं भूमि त्वयि परिणतायां न हि परं त्वमेवा स्वात्मानं प परिणमयितुं विश्ववपुषा चिदानन्दाकारं शिवयुवतिभावेन बिभृशे तवाज्ञाचक्रस्तं तपनशिकोटिद्युतिधरं परं शम्भुं वन्दे परि परिमिळित परचिता यमाराध्यन् भक्त्या रविशिशिशुची नामविषये निरालोके लोके निवसति हि भालोके भुवने विशुद्धौ ते शुद्ध स्फटिकविशदं व्योमजनकं शिवं सेवे देवि अपि शिव सा शिव सामना व्यवसिता योगकांत यांत शशि किसप्यशरण हे विधुन्ता वी, त्वंता विलसती चौरव जगती स मुन्मील संविकमकर भजे हम सद्वन्व किमपि महतां मानसचरं यदालापादष्टा दशगुणितविद्या परिणतिः यदा दत्ते दोषाद्गुणमखिलं मध्यपय इव तव स्वाधिष्ठाने कुत वह निरतं तमीडे संवर्तम् जननि महतीं तां च समयां यदा लोके लोकान् दहति महति क्रोधकलिते दयाद्राया दृष्टि शिशिरमुपचारं रचयति तटित्वं शक्य तिमिरि परिपन्दि स्फुरणया स्फुरन्नारत्न भरणपरिणन्देन्द्रधनुषं तव स्यामं मेघं कमपि मणिपूरैकशरणं निषेवे वर्षन्तम् अरमिहरितप्तं त्रिभुवनम्